शिवापराधक्षमापणस्तोत्र। आदौ कर्मप्रसङ्गात् कलयति कलुषं मातृकुक्षौ स्थितं मां विण्मोत्रा मेध्यमध्ये क्वथयति नितरां जाठरो जातवेदाः। यद्यद्वै तत्र दुःखं व्यथयति नितरां शक्यते केन वक्तुं क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो। बाल्ये दुःखातिरेकान्मललुलितवपुस्तन्यपाने पिपासुः नो शक्तश्चेन्द्रियेभ्यो भवमलजनिता जन्तवो मां तुदन्ति। नानारोगातिदुःखाद्रुदितपरवशः शङ्करं न स्मरामि क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो। प्रौढोऽहं यौवनस्थो विषयविषधरैः पञ्चभिर्मर्मसन्धौ दष्टो नष्टो विवेकः सुतधनयुवतिस्वादसौख्ये निषण्णः। शैवी चिन्ताविहीनं मम हृदयमहो मानगर्वाधिरूढं क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो। वार्धक्ये चेन्द्रियाणां विकलगतिमतिश्चाधिदैवादितापैः प्राप्तैरोगैर्वियोगैर्व्यसनकृशतनुर्ज्ञप्तिहीनश्च दीनम्। मिथ्यामोहाभिलाषैर्भ्रमति मम मनो धूर्जटेर्ज्ञानशून्यं क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो। स्नात्वा प्रत्यूषकाले स्नपनविधिविधौ नाहृतं गाङ्गतोऽयं पूजार्थं वा कदाचिद्बहुतरगहने खण्डबिल्वीदलं वा नानीता पद्ममाला सरसि विकसिता गन्धपुष्पैस्त्वदर्थं क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो। दुग्धैर्मध्वाज्ययुक्तैर्दधिगुडसहितैः स्नापितं नैव लिङ्गं नो लिप्तं चन्दनाद्यैः कनकविरचितैः पूजितं न प्रसूनैः। धूपैः कर्पूरदीपैर्विविधरसयुतैर्नैव भक्षोपहारैः क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो। नो शक्यं स्मार्तकर्म प्रतिपदगहने प्रत्यवायाकुलाढ्ये श्रौते वार्ता कथं मे द्विजकुलविहिते ब्रह्ममार्गानुसारे। तत्त्वे ज्ञाते विचारे श्रवणमननयोः किं निधिध्यासितव्यं क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो। ध्यात्वा चित्ते शिवाख्यं प्रचुरतरधनं नैव दत्तं द्विजेभ्यो हव्यन्ते लक्ष्यसङ्ख्यैर्हुतवहवदनेनार्पितं बीजमन्त्रैः। नो तप्तं गाङ्गतीरे व्रतजपनियमैरुद्रजाप्यं न जप्तं क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो। नग्नो निःसङ्गशुद्धस्त्रिगुणविरहितो ध्वस्तमोहान्धकारो नासाग्रन्यस्तद्दृष्टिर्विदितभवगुणो नैव दृष्टः कदाचित्। उन्मन्यावस्थया त्वां विगतगतिमथिः शङ्करं न स्मरामि। क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो। स्थित्वा स्थाने सरोजे प्रणवमयमरुत्कुम्भिते सूक्ष्ममार्गे शान्ते स्वान्ते प्रलीने प्रकटितविभवे दिव्यरूपे शिवाख्ये लिङ्गाग्रे ब्रह्मवाक्ये सकलतनुगतं शङ्करं न स्मरामि। क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो। हृद्यं वेदान्तवेद्यं हृदयसरसिजे दीप्तमुद्यत्प्रकाशं सत्यं शान्तस्वरूपं सकलमुनिमनःपद्मषण्डैकवेद्यं जाग्रत्स्वप्ने सुषुप्तौ त्रिगुणविरहितं शङ्करं न स्मरामि। क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो। चन्द्रोद्भासितशेखरे स्मरहरे गङ्गाधरे शङ्करे सर्पैर्भूषितकण्ठकर्णविवरे नेत्रोत्थवैश्वानरे दन्तित्वत्कृतसुन्दराम्बरधरे त्रैलोक्यसारे हरे मोक्षार्थं कुरु चित्तवृत्तिममलामन्यैस्तु किं कर्मभिः। किं यानेन धनेन वाजिकरिभिः प्राप्तेन राज्येन किं किं वा पुत्रकलत्रमित्रपशुभिर्देहेन गेहेन किं। ज्ञात्वैतत्क्षणभङ्गुरं सपदि रे त्याज्यं मनो दूरतः स्वात्मार्थं गुरुवाक्यतो भज भज श्रीपार्वतीवल्लभम्। पौरोहित्यं रजनिचरितं ग्रामणीत्वं नियोगो माठापत्यं ह्यनृतवचनं साक्षिवादः परान्नं ब्रह्मद्वेषः खलजनरतिः प्राणिनां निर्दयत्वं मा भूदेवं मम पशुपते जन्म जन्मान्तरेषु। आयुर्नश्यति पश्यतां प्रतिदिनं याति क्षयं यौवनं प्रत्यायान्ति गताः पुनर्न दिवसाः कालो जगद्भक्षकः। लक्ष्मीस्तोयतरङ्गभङ्गचपला विद्युच्चलं जीवितं तस्मान् मां शरणागतं करुणया त्वं रक्ष रक्षाधुना। तस्मान् मां शरणागतं करुणया त्वं रक्ष रक्षाधुना। इति शिवापराधक्षमापणस्तोत्रम्।